ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ವೃದ್ಧಿಯೋಗದ ಆದಿತ್ಯವಾರದ ದಿನವಿದು ಹಾಗಾಗಿ ಈ ಆದಿತ್ಯವಾರವು ಶಕ್ತಿಶಾಲಿಯಾಗಿದೆ ಇಂದು ನಾವು ಶ್ರೀರಾಮದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀರಾಮಕರ್ಣಾಮೃತದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀರಾಮ ಪಂಚರತ್ನಂ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಪ್ರಾತಃ ಕಾಲದಲ್ಲಿ ಹಾಗೂ ಸಾಯಂಕಾಲದಲ್ಲಿ ತಲಾ ನೂರ ಎಂಟು ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಬದುಕಿನಲ್ಲಿ ಉತ್ತರೋತ್ತರ ಅಭಿವೃದ್ಧಿಯಾಗುತ್ತದೆ ವಿಘ್ನಗಳು ದೂರವಾಗುತ್ತವೆ ಶಾರೀರಿಕ ಕಷ್ಟ ಮತ್ತು ಮಾನಸಿಕ ನೋವು ದೂರವಾಗುತ್ತದೆ ಹಾಗೂ ಮಾನಸಿಕ ಚಿಂತೆಯನ್ನು ಈ ಮಂತ್ರ ದೂರ ಮಾಡುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಅರ್ಧ ತಲೆನೋವಿನ ಸಮಸ್ಯೆ ಇರುವವರು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ತುಂಬೆ ಎಲೆಗಳನ್ನು ತಂದು ಅವುಗಳನ್ನು ಚೆನ್ನಾಗಿ ತೊಳೆದು ಜಜ್ಜಿಕೊಂಡು ಈ ಎಲೆಗಳಿಂದ ರಸವನ್ನು ತೆಗೆಯಿರಿ ನಂತರ ಈ ರಸವನ್ನು ಚೆನ್ನಾಗಿ ಶೋಧಿಸಿಕೊಳ್ಳಿ ಈ ರಸದ ಎರಡೆರಡು ಹನಿಯನ್ನು ಮೂಗಿನ ಹೊಳ್ಳೆಗಳಿಗೆ ಹಾಕಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಅರ್ಧ ತಲೆನೋವಿನ ಸಮಸ್ಯೆ ನಿವಾರಣೆಯಾಗುತ್ತದೆ ಈ ಮನೆಮದ್ದನ್ನು ಬೆಳಿಗ್ಗೆಯ ಸಮಯದಲ್ಲಿ ಉಪಯೋಗಿಸಬೇಕು ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡಾದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಶ್ರೀರಾಮ ಜಯಂ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठे नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम्